देवतस्मै नमस्ते। ओम श्री जगन्नाथ देवीभ्यो नमः। ओम शुभं भवतु, मङ्गलं भवतु, आत्मसरसिग्रहणं भवन्तु। ओम श्री मम्मी कोई बता? गोविन्दाय नमः। ओम श्री पटकाय नमः, श्री पटकाय नमः, श्री पटकाय नमः। ओम श्री पटकाय नमः, श्री पटकाय नमः। ओम देवीभ्यो नमः। ओम शुभं भवतु, मङ्गलं भवतु, आत्मसरस्वती कल्याण भवन्तु। ओम पटदेवी ओम शिरसि स्वाहा। ओम नेत्र वसण। ओम हृदय नमः। ओम कमजेम नमस्कार करोमि। ओम शुभं भवतु, शुभं भवतु। ओम नमो नागदेवीभ्यो नमः। ओम स्वस्ति, ओम स्वस्ति। प्रजापति परिपालय महि महिषः गोमन नित्य लोक समता सुखिनो भवन्तु। काल वर्षति पृथिवी सस्य शालिनी शनि गया। ओम स्वस्ति, ओम स्वस्ति, ओम स्वस्ति देवीभ्यो नमः। ओम अमृत पस्तरणमसि स्वाहा। ओम अमृत विधानमसि स्वाहा। ओम सत्यं जस श्रीमहे जस देवेय नमः। ओम स्वाहा। ओम ओम बाण में आयस्तु। ओम नासर में प्राणस्तु। ओम अक्षर में चक्षुरस्तु। ओम कर्ण में श्रतमस्तु। ओम बाहु में बलमस्तु। ओम उर्वर में ओजमस्तु। ओम अरिष्टानि मेंगानि सहसन्तु। ओम शुभं भवतु, शुभं भवतु। ओम गणपति देवीभ्यो नमः। ओम पुष्पाणि समर्पयामि तत् नमस्कार। गणपति देवी पुष्पाणि समर्पयामि तत् नमस्कार करोमि। जाऊ कोण। ओम शुभं भवतु, शुभं भवतु, शुभं भवतु। ओम भूर्भुवः पुन्हातु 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 पुन्हानुतरु पुन्हातु पुन्हातु पुन्हान्तु पुन्हातु प्रोक्षम। ओम भूर्भुवः स्वाहा। ओम नमो नाम देवीभ्यो नमः। ओम श्री श्री बटक नमः, श्री बटक नमः, श्री बटक नमः, श्री बटक नमः। ओम श्री बटक नमः, श्री बटक नमः, श्री बटक नमः, श्री बटक नमः। ओम श्री बटक नमः, श्री बटक नमः। बट देवीभ्यो नमः। ओम बट देवी ओम श्री स्वाहा। ओम नेत्रं भोसोड। ओम हृदय नमः। ओम कविते ओम नमो नमो नाम देवीभ्यो नमः। ओम सर्वदेवीभ्यो नमः।